नमस्ते भगिनी। ॐ श्री गुरुभ्यो नमः। अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं कालीयमर्दने भगवदनुग्रहवर्णनम्। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तिथपन्नगे अमरताडितदुन्दुभिसुन्दरम् वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरम् व्यहरथाः करतालमनोहरम् त्वदवभग्नविभुग्नफणा गणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभाव विलीन हृदो हिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकनप्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौरजवारिधिमध्यकम् फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरम् व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररन् द्रवकु स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्ध समन्ततः प्रबुधितानथ पालय पालयेत्युदयदार्तरवान् पशुपालकान् अवितुमाशु पपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीयमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। उत्तमं भगिनि, नैस्, धन्यवादः। धन्यवादः। नमस्ते भगिनि। अथ षट्पञ्चाशत्तमं दशकं कालीयमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्पितकुण्डलमण्डलः
सुचिरमीशननर्थिन सारी रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिर्सुन्दरम् वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरम् व्यहरथाः करताल मनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपतावसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीन हृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुपुरीश भवन्त मयन्त्रितम् फणिवधूगण प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि मूर्तिरवानमत् रमणकौ व्रजवारिधिमध्यगम् फणिरिपूर्ण करोति विरोधिताम् इति भवत्वचनान्यतिमानयन् फणिपतेर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजत् ज्वलितहारदुकूलविभूषितः तटकतैः प्रमदाश्रुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ निशिपुनस्तमसाव्रजमन्दिरम् व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकुशानुररुन्ध समन्ततः प्रबुधितानथ पालयेद्युदयदातरवान् पशुपालकान् अवितुमाशुपपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालियमर्दने भगवदनुग्रहवर्णनन्नाम षट्पञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते I just recommend you that just try to take that breath at the end of the pada, as the pada is very short. I will ask two places only, 6th shloka, first and second pada. Ramanakam, 6th only. Yes. रमणकौ व्रजवारिधिमध्यगम् फणिरिपूर्ण करोति विरोधिताम्
Tripurna Purasva. Correct. 8th shloka, 4th pada. दवकृशानुररुन्ध समन्ततः No. Davakrisha. दवकृशान् Earlier Kasha you said, I think only. But it sorry. is huh? दवकृशानुररुन्ध समन्ततः Davakrisha Nurarundha Samantata. Yes. Right. Dhanyawada. धन्यवादः नमस्ते भगिनी। Namaste Bhagini. अथ श्रीमन्नारायणीयम् षट्पञ्चाशत्तमम् दशकम् कालीयमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिसुन्दरम् पियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरम् व्यहरथाः करतालमनोहरम् त्वदवभग्नविभुग्नपणागणे गलितशोणितशोणितपाथसि फणिपदाववसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुतद्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकनप्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौव्रजवारिधिमध्यगम् फणिरिपुर्नकरोति विरोधिताम् रमणकौव्रजवारिधिमध्यगम् फणिरिपुर्नकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमनिव्रजज्वलितहार दुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ निशिपुनस्तमसाव्रजमन्दिरम् व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्ध समन्ततः प्रबुधितानथ पालय पालयेद्युदयदार्तरवान् पशुपालकान् अवितुमाशु पपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीयमर्दने भगवद् अनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Nicely chanted. First shloka, second pada.
सुचिरमीश ननर्थितपन्नगे Nanartitha. First Anar- takara is not the Mahaprana. Last tha is a Mahaprana. Nanartitha, not Nanarthita. Okay. Okay. Nanarthitha. Bhagini. Okay. Third shloka, second pada. Third shloka, second pada. Yes, sir. Okay. Galita shonita shonita pathasi. Shonita, na. It should be na. Huh? Galita shonita shonita pathasi. Correct, Bali. Sixth shloka, fourth pada. Sixth shloka, fourth pada. Panipatirniragaduragai samam. Duragai samam. Right? Duragai That samam. visargam takes that halanta sakara sound. Yes. Is dura. Panipatirniragaduragai samam. Bhagini. Yes, correct. धन्यवादः. Okay. धन्यवादः भगिनी. धन्यवादः. नमस्ते भगिनी. नमस्ते भगिनी. अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं कालियमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्पितकुण्डलमण्डलः सुचिरमीषणनर्थितपन्नगे अमरताडिततुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय दधुन्नतमुन्नतम् परिमथन् पदकपङ्गरुहाचिरं व्यहरदाः करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे दलितशोणितशोणितपादसी फणिपताववसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुतत्वदनुभाव विलीनहृदोहिताः अयि पुरैव चिराय परिश्रुतत्वदनुभाव विलीनहृदोहिताः मुनिभिरप्यनवाप्य पथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्ति विलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवाणमत् रमणकौव्रजवारिधिमध्यगं फणिरिपुर्न करोति विरोधिताम् इति भवत्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रज ज्वलितहारतु कूलविभूषितः तटगतैः प्रमदाश्रुमिश्रितैः समगथा स्वजनैर्दिव सावधौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपदि तत्र भवच्चरणाश्रये तव कृशानुररुन्ध समन्ततः प्रबुधितानथ पालय द्युदयदातरवान् पशुपालकान् अवितुमाशु पपाथमहानलं किमिह चित्रमयं खलु ते मुखम् शिखिनि वर्णित एव हि पीतता
परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हरहरे दुरितैः सगमे गतान् इति श्रीमन्नारायणीये कालियमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Some places I have to clarify from you. First shloka, second pada. सुचिरमीषणनथितपन्नगे. Third is only takara. Nanartitha. Last tha is a Mahaprana. Last text. Natitha. Bhagini. Okay. In my Bible it is reverse Bhagini. Sorry. Suchiramishana-natitha-pannage. Yes, Bhagini. Second shloka, fourth pada. Vyaharadah karatala-manoharam. Vyaharatha, tha Mahaprana. Vyaharatha. Vyaharadah karatala-manoharam. Fourth shloka, third pada. Munibhirapyanavapyapathaistavaihi. Stavaihi. There is no Mahaprana here. Yes, correct, Bhagini. Then ninth shloka, first and second pada. Prabudhita-nath palaya palaye dyudayada-taravan pashupalakan. First and second pada is to be said continuously. You know, Yes, no? Yes. Correct. 10th shloka, first pada. Shikhini varnata eva gipitata. Correct. Varnata. Earlier I heard Varnita. Huh? It Yes, is correct now. Yes. And fourth pada. Same shloka. Bhagini? Same shloka, fourth pada. Okay. Hara hare duritai sagame gatan. Gadan. Gadan. Gadan it should be. No? Hara hare duritai sagame gadan. Bhagini. Dhanyavadah. Dhanyavada. Namaste Bhagini. Namaste Bhagini. Can I start? Yes, please. Narayaniyam षट्पञ्चाशत्तमं दशकं कालियमर्दने भगवदनुग्रहवर्णनं रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तित्थपन्नगे अमरताडितदुन्दुभिः सुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरथः करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुतत्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुबुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकन
प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवान्मत् रमणकौव्रजवारिधिमध्यगम् फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूल विभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ निशिपुनस्तमसा व्रजमन्दिरम् व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशा निशिपुनस्तमसा व्रजमन्दिरम् व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्ध समन्ततः प्रबुद्धितानथ पालय पालयेत्युत प्रबुद्धितानथ पालय पालयेत्युदय प्रबुद्धितानथ पालय पालयेत्युदयदार्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीयमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते This fifth shloka, fourth para. त्वयि समर्पितमूर्तिरवानमत् Seventh shloka, fourth para. समगथा स्वजनैर्दिवसावधौ धन्यवादः Namaste, Bhagini. नमस्ते Yes, भगिनी please start, Bhagini. Namaste. Start, Bhagini, please. अच्छा इति अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं कालीयमर्दने भगवदनुग्रहवर्णनं रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तितः पन्नगे अमरताडितदुन्दुभिसुन्दरम् पियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरम् व्यहरथात् करतालमनोहरम् त्वदवभग्नविभुग्नपणागणे गलितशोणितपाथसि फणिपतावसीदत्
फणिपतावसीदति सन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुतत्वदनुभावविलीन हृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकन प्रविकसत्करुणा कुलचेतसा फणिपतिर्भवताच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौव्रजवारिधिमध्यगम् फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजज्वलितहारदुःकुलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ निशिपुनस्तमसाव्रजमन्दिरम् व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये तव कृशानुररुन्ध समन्ततः प्रबुधितानथ पालय पालयेत्युदयदातरवान् पशुपालकान् अवितुमाशु पपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि इति नु श्रीमद्ने भगवदनुग्रहण नाम षट्पञ्चाशत् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते Yes, Bhagini. Last shloka, please. फुल श्लोक Last shloka, Bhagini. शिखिनिवर्णत एव हि पीतता परिलसदुना क्रियोत्सवो इति मत्तः पशुवैमुत्थितैर्विभो हर हरे दुरितैः इति श्रीनारायणी श्रीमन्नारायणी समाप्तं नारायण
nicely chanted, Bhagini. Actually, much net issue at my end. So, but nice chanted. Dhanyavadaha. ಧನ್ಯವಾದಗಳು ಭಗಿನಿ. Dhanyavadaha. ಧನ್ಯವಾದಗಳು. Dhanyavadaha. Anuradha Sampath Bhagini. ನಮಸ್ತೆ ಭಗಿನಿ. I think you have become the host now. Will you please? That's why Bhagini, suddenly I have become the host and so I was in iPad, so I logged out and I logged in. Shall we chant now, sir? Madam, Yes. So please spotlight both of us first and then start. Yeah, I have spotlighted, madam, both of us. And then okay, Bhagini. Yes, Bhagini, please start. अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं कालियमर्दने भगवदनुग्रहवर्णनं रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तिथ पन्नगे अमरताडितदुन्दुभिः सुन्दरं प्रियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहा चिरं दहन्तः करतमनो तदवभग्न विभुग्न फणागणे गलितशोणितशोणसि फणिपता ववसीदिति सन्नता तदबलास्तव बाधव पादयो अयि पुरैव चिराय परिसृतत् वदनुभाव विलीन हृदोहिता मुनिभिरप्यनवाप्यपतैस्तवैः नुनूरीश भवन्तमयन्त्रितं फणिवधूजन भक्तिविलोकन प्रविकसत् करुणाकुल चेतसा फणिवधूजन भक्तिविलोकन प्रविकसत् करुणाकुल चेतसा फणिपतिर्भवदाच्युत जीवितः तयि समर्पितमूर्तिरवानमत् रवणकौव्रज वारिधिमध्यगं फणिरिपूर्ण करोति विरोधिता इति भवद्वचनान्य तिथिमायन् फणिपतिर्निरगा समं फणिवधूजन फणिवधूजन दत्तमणिव्रज ज्वलित फणिवधूजन दत्तमणिव्रज ज्वलितहार दुकूल विभूषितः तटगतैः प्रमदाश्रुवि मिश्रितैः समगथा स्वजनैर्दिवसा वधौ निशिपुनस्तव सौव्रजमन्दिरं व्रजितुमक्षमयेव जनोत्तरे स्वपति तत्र भवच्चरणाश्रये तव कृशानुररुन्ध समन्ततः प्रबुधितानथ पालय पालये उदयदार्तरवान् पशुपालका अवितुमाशुपपाथ महाबलम् किमिह चित्रमयं खलु ते मुखं शिखिनिवर्तन एव हि पीतता परिलसत् यधुना क्रियाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदा इति श्रीमन्नारायणीये कालियमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरु भगवन्नमस्ते नारायणाखिलगुरु भगवन्नमस्ते. Okay, nicely chanted, Bhagini. Third shloka, third pada.
Hanipatavavasidati sannataha. Okay, Bhagini. Fifth shloka, first and second pada. Hanivadhu jana bhakti vilokana pravikasat karuna kula chetasa. Hanivadhu gana it is. Hanivadhu jana bhakti vilokana Jana no Bhagini. pravikasat It is not Jana. karuna kula chetasa. It is not Jana, it is Gana. Hanivadhu Gana. Unable to hear, Bhagini. Maybe net issue, Bhagini. Very low net at my end. Can you hear me now? Can you hear me? Bhagini? Are you able to hear me now? Not able to hear, Bhagini. You are not able to hear I'm me? not able to hear. Now, Bhagini? I don't know whether others are able to hear, but I'm not able to hear what you're saying. Now? Are you able to hear me? I'm not able to hear, Bhagini. Not able to hear, Bhagini. Not? I'm not able to hear, Bhagini, what you're saying. Okay, Bhagini. Actually, net issue at my end, I think, because... Can you please go out and then come again, Bhagini? Because I'm not Okay. able to hear. Okay, okay. Namaste, Bhagini. Bhagini, are you able to hear me now? Yes, I can hear you now, Bhagini. How I can hear, Bhagini? Fifth shloka, first pada, Hanivadhu Gana, it is not Jana. Gana, Bhagini. Gana. Okay. Gana. Gana. Then, Bhagini. Okay, Bhagini. Then, fifth shloka, first, second, okay. Correct, Bhagini. Eighth shloka, first pada. Rishi punastava tau vraja mandiram. Net is Yes, Bhagini, please decide. Okay. Any other problem, Bhagini? Apart from the 8th sloka, first pada, is it correct, Bhagini? Nishi punastava tau vraja mandiram. Yes, Bhagini. Correct, Bhagini. 10th shloka, first pada, Bhagini. Shikhini varnata yevahi pitata. Shikhini only, no? You are saying ni or ni? Ni. Shikhini. Ni only. Okay, Bhagini. No, it's not there. It is nakara. Ni. Shikhini. Shikhini. Bhagini. The next person is, please spotlight, and you should be there in the meeting till end, Bhagini. Okay, Bhagini. Okay, Bhagini.
नमस्ते भगिनी। देवी चित्रा भगिनी, please. नमस्ते नमस्ते। भगिनी। अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं कालीयमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तितपन्नगे अमरताडितदुन्दुभि सुन्दरं वियति गायति दैवतयौवते नमति यत्यतमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्गरुहाचिरं व्यहतराः करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपदाववसीदति चन्नताः तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिस्तुतद्वदनुभावविलीनहृतो हिताः मुनिभिरप्य नवाप्य पथैस्तवैः नुनुपुरीश भवन्तमयन्त्रितम् फणिवधूगण भक्तिविलोकन प्रविकसत् करुणाकुलचेतसा फणिपतिर्भवदाच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौव्रजवारिधि मध्यगम् फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यति मानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजन दत्तमनिव्रजज्वलितहारतु कुलविभूषितः तदगतैः प्रमदाश्रुविमिश्रितैः समगधा स्वजनैर्दिवसावधौ निशिपुनस्तमसाव्रजमन्दिरम् व्रजितुमक्षमयेव जनोत्करे स्वपदि तत्र भवच्चरणाश्रये तव कृशानुररुन्ध समन्ततः प्रबुद्धितानथ पालय पालयेद्युदयदातरवान् पशुपालकान् अवितुमाशु पपाथ महानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीयमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते धन्यवाद Nicely chanted. Only that title is Kaliyamardane Bhagavadanugraha Varnanan Nama. भगवदनुग्रहवर्णनं नाम Yes, Bhagini. Second shloka, fourth pada. व्यहरथः करतालमनोहरम् Correct. Seventh shloka, full Bhagini. फणिवधूजन दत्तमनिव्रज ज्वलितहारदु कुलविभूषितः Jwalitahara Dukula. Ku is Dirgha. Dukula Vibhushitaha. Yes, continue. तडकतैः प्रमदाश्रुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ Tata. Ta must be clearly heard. तडक
तटगतैस् 10th shloka, first pada. शिखिनि वर्णत एव हि पीतता Eva hi pitata, that he is rasva. शिखिनि वर्णत एव हि पीतता भगिनि धन्यवादः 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 नमस्ते भगिनी। नमस्ते भगिनि अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं कालियमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्बितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं विहरतः करतालमनोहरं त्वदवभग्नविभुग्नपणाघने गलितशोणितशोणितपातसि फणिपताववसीतति सन्नताः तदपलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुदत् वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपतैस्तवैः नुनुवुरीश भवन्तमयन्त्रितं पणिवधूगण भक्तिविलोकन प्रविकस करुणाकुलचेतसा फणिपतिर्भवदाच्युजीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौव्रजवारिधिमध्यघं फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगातुरगैः समं फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तडगतैः प्रमदाशु विमिश्रितैः समगता स्वजनैर्दिवसा समकता स्वजनैर्दिवसावधौ निशिपुनस्तमसाव्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशाणुररुन्ध समन्तदः प्रबुद्धिता नथ पालय पालयेद्युदयतात्र वा प्रबुदिता नथ पालय पालयेत् युदयदातरवान् पशुपालकान् हवितुमाशु पपात्थ महानलं किमिह चित्रमयं खलु ते मुखं शिखिनि वर्णत एव हि पीतता परिलसत् यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गतान् इति श्रीमन्नारायणीये कालियमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते भगवदनुग्रहवर्णनम् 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 Bhag should be clearly, fully and clearly say. Okay. Third shloka, first and third pada.
Third Vada- shloka, first pada. वदव भग्न विभुग्न पणागणे गलित शोणित पातसि पणिपतावसीदति सन्नताः तदपलास्तव माधव पादयोः Pranipata vavasidati. पणिपतावसीदति सन्नताः. In that letter word, Pranipata vavasidati, only pa is the Mahaprana. Okay. Astu. Then fifth shloka, third pada. पणिपतिर्भवदाच्युतजीवितः. One more time, Bhagini, please. पणिपतिर्भवदाच्युतजीवितः. Bhavatachuta, right? Bhavata, it is not da. पणिपतिर्भवदाच्युतजीवितः. Tachuta. Ta it is. दाच्युत. Okay. Sixth shloka, second pada. पणिरिपूर्ण करोति विरोधिताम्. Correct, Bhagini. Seventh shloka, third pada. तटगतैः प्रमदाशु विमिश्रितैः. Sometimes in a hurry, if we say no, it like comes like the tadagata. If no, we go slowly. Tata, it should come like this. Okay. Okay. Ninth shloka, I think you corrected yourself, but that first and second pada one more time. प्रबुदितानत पालय पालयेद्युदयता युदयदातरवान् पशुपालकान्. Prabudhita, that ta, next ta, dhi, after that ta, that is not the Mahaprana. Prabudhita natha. Only that dha and tha are the Mahaprana here. प्रबुदितानत sorry Prabudhita. प्रबुदिता नथ पालय. Okay. Yes, Bhagini. Then 10th shloka, second pada. परिलसत्यधुना क्रिययाप्यसौ. परिलसत्यधुना. Correct, Bhagini. धन्यवादः. धन्यवादः भगिनी. धन्यवादः. धन्यवादः.